महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै
नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च
महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः।
ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च
नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देव
देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै
नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वधाय स्वाहायै नित्यमेव नमो नमः।